हरि ओम्। आरो सूर्य श्रोतॄणां स्वागतमस्ति। दी मदर् इति श्री अरविन्दस्य संस्कृत पार्श्वं पश्यन्तः स्मः। वस्तुतः अद्य प्रायः आगामी अपि विशेषविषये वयं पठन्तः स्मः। कः सः धनम् इति विषये। तत्र धनस्य विषये कथम् अस्माकम् आलोचना भवतु, कथं स्वीकरणीयं, कथं व्यवहरणीयम् इति अत्र श्री अरविन्दस्य उद्देशः कः इति वयम् अत्र परिशीलयामः। धनम् एकस्याः विश्वशक्तेः प्रत्यक्ष प्रतीकम्। इयं शक्तिः भूतले आविर्भूय प्राणमये अन्नमये च स्तरे क्रियां करोति। फिजिकल एंड वाइटल अपरिहार्या इयं बाह्य जीवनस्य पूर्ण प्रस्फुटनार्थं मूलतः यथार्थ क्रिया दृष्ट्या च इयं भगवतः एव शक्तिः। एषा अपि तत्र देवी शक्तिः एव धनम् इति। किन्तु भगवतः अन्यशक्तयः इव इयम् अपि अत्र पराधीना। अन्यथा पराधीनः तथा एषा एनर्जी इति आङ्ग्लभाषायां वक्तुं शक्यते, प्रायः अपि पराधीना इति। किन्तु तेषामपेक्षया एतस्य उपरि निम्नप्रकृतेः प्रभावः बहु भवति। निम्नप्रकृतेः अज्ञाने एषा मानवेन अहङ्कारस्य उपयोगार्थं बलात् अपहर्तुं शक्नोति, अथवा असुरशक्तिभिः स्वप्रभावैः अधिकृत्य विकृत्य च निज उद्देश्यार्थं प्रयोक्तुं शक्यते। ये यथा स्वीकुर्वन्ति तन्निमित्तम् उपयोगं कुर्वन्ति। इयं खलु धन प्रभुत्व कामवासनः इत्युक्ते वेल्थ, पवर् एंड डिजायर। एतेषु तत्र यदि कामनाः चेत् एतासु तिसृषु शक्तिषु अपि अन्यतमा अस्ति एषा धनशक्तिः। एतस्याः मानवस्य अहङ्काराय असुराय च प्रबलतम आकर्षणयुक्ताः। वस्तुतः एताः सर्वाः अपि अत्यन्त आकर्षणयुक्ताः भवन्ति। इत्युक्ते सर्वाः इत्युक्ते तिस्रः अपि। आसां धारकाः सामान्यतया आसु अनुचितरीत्या अधिकारं स्थापयन्ति, आसां दुरुपयोगं च कुर्वन्ति। इत्युक्ते तत् त्रयाणां विषये प्रभुत्वम् इत्युक्ते किं? तत्र पवर्, कामना इत्युक्ते अस्माकं डिज़ैर्स्, तथा एव धनम् इत्युक्ते अस्माकं वेल्त् इति यत् वयं चिन्तयामः, एतेषां निम्नप्रकृतेः प्रभावात् दुरुपयोगम् अपि कुर्वन्ति। अतः एव आदौ एव उक्तम्, एषा शक्तिः अपि पराधीना इति। धनस्य अभिलाषिणः तस्य रक्षकाः वा प्रायेण न धनस्य अधिकारिणः, अपि तु तेन अधिकृताः भवन्ति। धनं सम्पादयामः, किन्तु अस्माकं सम्पादनेन अस्माकं प्रयत्नेन धनम् आगतं, परन्तु तत्र अज्ञानेनैव वयं तस्य अधीनाः भवामः इति अत्र सूचयति। अतः न धनस्य अधिकारिणः अपि तु तेन अधिकृताः भवन्ति। बहुकालात् असुरेण अधिकृतस्य दुरुपयुक्तस्य च धनस्य दूषित प्रभावात्
विरलाः एव आत्मानं रक्षितुं शक्नुवन्ति। एवं धनं यदि आगच्छति अस्माकं व्यवहारः एवं भवति इति धनस्य उपरि तत्र किमपि अभियोगं कुर्वन्तः धनात् दूरं गच्छन्तः सन्ति केचन। तत्र अत एव प्रायः सर्वाः अपि आध्यात्मिक साधना पद्धतयः धनविषये पूर्णतया आत्मसंयमम् अनासक्तिं च कुरुत धनं प्रति समस्त बन्धनानि वित्तैषणायाः सकलां वैयक्तिकीम् अहम्मयीं च वासनां त्यजत इति साग्रहम् उपदिशन्ति। तदेव अतः अत्र धनस्य उपरि अभियोगं कुर्वन्तः तस्मात् दूरं भवन्तु इत्येव तत्र बहवः वदन्तः भवन्ति। किन्तु तासु काश्चन धनसम्पदोः स्पर्शमपि निषेधन्ति। दारिद्र्यं जीवनस्य रिक्ततां च अनन्याम् आध्यात्मिक अवस्थाम् उद्घोषयन्ति। एतत् दुर्दैववशात् इत्युक्ते यदि धनं नास्ति तत्र तदेव आध्यात्मिकं जीवनम् इत्यपि चिन्तयन्तः भवन्ति। किन्तु इयं भ्रान्तिः एव। अनया धनशक्तिः विरोधिशक्तीनां हस्ते एव तिष्ठति। एतत् अस्माभिः द्रष्टव्यम्, अवधानं करणीयम्, अवधेयम् अस्ति। किं वदति श्री अरविन्दः, किं वदति किल अत्र? यदि उत्तमाः उन्नताः धनस्य दूरात् यदि गच्छन्ति तर्हि दुष्टाः तस्य आकृष्टाः भवन्ति, दुष्टाः तत् प्राप्तुं प्रयत्नं कुर्वन्ति। यदि दुष्टानां दुर्जनानां हस्ते धनं भवति तर्हि तत् दुष्कार्यार्थमेव उपयोगः भवति। अतः सः दोषः इति। अतः अनया धनशक्तिः विरोधशक्तीनां हस्ते एव तिष्ठति। यतोहि इयं भगवतः शक्तिः तस्मै अस्याः पुनर्जयः दिव्यजीवनार्थं दिव्यतया अस्याः उपयोगः साधकाय विज्ञानमय मार्गः। इत्युक्ते अत्र एतत् तदर्थं तत्र सत्कार्यार्थम् उपयोगः करणीयः इत्युक्ते तत्र तस्य दुष्टेभ्यः तत् स्वीकृत्य तत् सदुपयोगः करणीयः भवति। धनशक्तेः तल्लब्धात् साधन संभारात् भोग्य समूहात् च युष्माभिः वैरागिवत् जुगुप्सापूर्वकं पराङ्मुखैः न भाव्यम् न अपि तेषु राजसिकी आसक्तिः न वा तेषां भोगे निरता दासत्व कार्यवृत्तिः पोषणाय वृत्तिः पोषणीया। इत्युक्ते यद्यपि धनं भवति अस्माकं व्यवहारः कथं भवेत् इति अत्र सूचितवान्। धनम् एका शक्तिः या श्रीमातुः अर्थे पुनर्जेतव्या तस्याः सेवार्थं च तस्यै समर्पणीया। धनं प्रति इयं दृष्टिः स्यात् युष्माकम्। स्पष्टं तत्र अवगतवन्तः इति चिन्तयामि। इत्युक्ते तत्र धनसम्पादनं तु भवेत्, किन्तु धनं यदि आगच्छति अस्माकं विचारः कीदृशः भवेत् इति अत्र सम्यक् सूचितवान्। अतः पुनः पुनः शृणुमः, अवगच्छामः, आचरामः। जयतु जयतु संस्कृतं, जयतु जयतु भारत।